ମୁଁ ଏଇ ସରିବୁ ଯିବି ଘରକୁ ତୁ ବସ। ଜାତ ସଦନିଷ୍ଟମାନ ପ୍ରତ୍ୟନମନସ୍ତେ ତତେ ସର୍ବତୋ ମୁଖ। ଓಂ ଭୂତ୍ୱା ଇଦମଗ୍ନୈः ଓಂ ଭୁବः ସ୍ୱାହା ଇଦମବାୟତିः ଓಂ ସ୍ୱः ସ୍ୱାହା ଇଦं ସୂର୍ଯ୍ୟାୟ ओं भूर्भुवस्व स्वाहा इदमग्निवायुसिद्धिभ्यः ओं तन्नो देववसविजत्यवसहेरोवसैष्टाजैष्टवद्धितमसुदानविष्टादेशङ्गुष्ठिब्रह्मं स्वाहा इदमग्नि वरुणाभ्याम् ओं सत्त्वनोऽग्निभावो भवति दिष्टोऽस्यासुदुष्टो अपयथनो वरुणदुरानं विहिमुरीकं सोमनाधि स्वाहा इदमग्नि वरुणाभ्याम् ओं अयः समभिसत्तामित्तामया श्रिययानमुद्यमहायसेनधैः स्वाहा इदमग्नैः ओं जके सदनभर्मजे सहस्रव्यक्त्यापासविदतामहं सत्यैभिन्नोच सवितो सद्विष्टो विष्टमुन्दत्तो मूर्धाः गुणाः स्वाहा विष्टुमूर्तिश्रुतिभ्यः ओं उदु समनभर्मपासमस्वदमाधमाभिमध्यमगुणसधाखापयवजित्य व्रते देवानवसोजिते साम स्वाहा इदं सदा तपये। ददामहे सुगन्धिं पुष्टिवरधनरोगारोगामिपब्रह्मणः मृत्युर्मुक्षमां स्वाहा ओंकारेश्वराय। ओम नमः शिवाय स्वाहा इदं ओंकारेश्वर महाविद्याय। ओम नमः शिवाय स्वाहा इदं ओंकारेश्वर महाविद्याय। ओम नमः शिवाय स्वाहा इदं ओंकारेश्वर महाविद्याय नमः। ओम कपटे कुंजपीति भयमने समुपस्थितं दुष्पक्तं मतक्तं हुं दुर्गे भगवती मम स्वाहा लिंगाकते नमः। ध्यान पुष्पांजलि गृहीत्वा पुरधर। गोपिनी बासिनी दुष्ट विनाशिनी धर बादिनी हासरते धर बादिनी हासरते घंट विनोदिनी डम्बरो बादिनी नृत्य विलासिनी नृत्यरते नृत्य विलासिनी नृत्यरते कुंकुम मदिनी कृष्ण सुलोचनी मंथर गामिनी गानरते मंथर गामिनी गानरते जय जय दुर्गति तारिणी भाविनी मानिनी पाळिनी दानिनी हे मानिनी पाळिनी दानिनी हे। ओम ह्रीं पार्वती अग्निकुंडे झाड पुष्पांजलि समर्पयामि समर्पयामि। ओम ह्रीं पार्वती स्वाहा पार्वती। ओम ह्रीं पार्वती स्वाहा पार्वती। ओम ह्रीं पार्वती स्वाहा पार्वती। ओम बिंदुसभाय स्वाहा बिंदुसभाय। शिवद्वारपालदेवताभ्यः स्वाहा शिवद्वारपालदेवताभ्यः ओम नन्दे भूतै स्वाहा नन्दे भूतै अनंत संसार महासमुद्रे मग्नसमभ्यो धरवासुदेव अनन्तरूपं किलिजोदयस्तं अनन्तरूपाय नमो नमस्ते स्वाहा अनन्ताद्यस्त्रनागपतिभो नमः भोर्भवो अनन्ताद्यस्त्रनागपतिभो स्वाहा अनन्ताद्यस्त्रनागपतिभो नमः ओम देवाय स्वाहा देवाय ओम ह्रीं सुभद्राय स्वाहा सुभद्राय ओम श्री कृष्णाय गोविंदाय गोपीचन्द्रवो स्वाहा जगन्नाथाय ओम श्री त्रिवंशकाय स्वाहा त्रिवंशकाय ओम वैनाप्रियाय स्वाहा वैनाप्रियाय ओम रत्नसिंहासनाय स्वाहा रत्नसिंहासनाय ओम नवपावत्याय स्वाहा ओम पद्मसंभाय स्वाहा पद्मसंभाय ओम चित्राय स्वाहा चित्राय ओम मायसिकावसाय स्वाहा मायसिकावसाय ओम नीलचक्राय स्वाहा नीलचक्राय नमः ओम रामनामाय रामचंद्राय रामभद्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः स्वाहा सीतारामाभ्यं नमः अंजलं लक्ष्मणाय स्वाहा लक्ष्मणाय ओम भंगभरताय